ॐ प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगो हुवेम प्रातर्जितं भगमुग्रगो हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्ध्रश्चिद्यं मन्यमानस्तुरश्चितु राजाचिद्यं भगं भिक्षीत्याह भगप्रणेतिर्भगसत्यराधः भगेवान्धियमुदवदतन्नः भगप्रणो जनयगोभिरश्वैः भगप्रणुभिर्नुवन्तस्याम उतेदानीं भगवन्तस्याम उत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयं देवानागं सुमतौ स्याम भग एव भगवागुम् अस्तु देवाः तेन वयं भगवन्तः स्याम तन्त्वा भगसर्व इज्जो हवीमि स नो भगपुर एता भवेह समध्वरायोषसो नमन्त दधिक्रावेव शुचये पदाय अर्वाचीनं वसुविदं भगन्नः रथमिवाश्वावाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासः वीरवतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीनाः यूयं पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगं सन्तमथा भागं चिकीरुषति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु भाग्यदेवतायै नमः। हरिः ॐ।